नमः सर्वेभ्यः। एतावता अस्माभिः सर्वेषां सूत्राणां सिंहावलोकनं कृतम्। अधुना अनुदितसवर्णस्य च प्रत्ययः इति सूत्रस्य विषये किञ्चित् पुनः विस्तारेण अस्य चिन्तनं कुर्मः। तत्र यदि भवतां सर्वेषां सकाशे कदाचित् पुस्तकं स्यात् इति अहं मन्ये। यदि पुस्तकम् अस्ति चेत् उद्घाटयन्तु। तत्र सूत्रमस्ति अनुदित सवर्णस्य चा प्रत्ययः। अधुना अनेन सूत्रेण सवर्णवर्णानां ग्रहणं कथं कर्तव्यं तद्विषये उच्यते। किन्तु सूत्रार्थम् एवं पश्यामः। अन् इति प्रथमं तत्र अण् इति उपयुक्तः वर्णः प्रत्याहारः। अण् इति कथनेन ऐ उन् इति न स्वीकर्तव्यम्। अस्मिन् सूत्रे अण् इति पदेन ऐ उन् ऋल् ऋक् ए ओङ् ऐ औच् है वरट् लन् एतावता नकारपर्यन्तं परेण नकारेण ग्राह्यम्। अण् इति स्पष्टम्। अन् इति नाम सर्वेषां स्वराणां तत्र सङ्ग्रहः अस्ति। तथा अयवरट् लण् इत्यादीनामपि तत्र स्वीकारः कृतः वर्तते। ततः उदित् उदित् किम् इति सर्वप्रथमं ज्ञातव्यम्। उदित् नाम किं? यस्य उकारस्य इत् संज्ञा वर्तते। उदाहरणं किं? कु चु टु तु पु। कुचु टु तु पु इति वर्तन्ते खलु वर्णाः। तत्र कु इत्यत्र उकारः वर्तते, तस्य उकारस्य इत् संज्ञा भवति। केन भवति इति अधुना तद्विषये सूत्रं तु साक्षात् न पठितम् अस्माभिः, किन्तु उपदेशे अच् अनुनासिक इत् इति सूत्रेण तस्य उ वर्णस्य इत् संज्ञा भवति। तस्य लोपः इत्यनेन तस्य लोपः अपि भवति। तादृशः यः उदित् वर्तते तस्य अपि ग्रहणं कर्तव्यम् इति अर्थः। किन्तु कदा उच्यते अप्रत्ययः? अत्र मया ह्यः विवृतम् एतत् पदं यत् प्रत्ययः इत्यनेन सफिक्स् इति न स्वीकर्तव्यम्। अत्र यदा यदा प्रत्ययः इति शब्दः उच्यते, अण् विच इज नॉट ordained, which is not ordained, that is that which is not vidhiyamanah, that which is not vihitah, that which is not prescribed, that kind of an we have to say. Okay, when there is a an which is not prescribed as adesha, agama, etc., that time there we have to take a savarnis also with that. For example, again I am going to go to the sutra. Ikah yan achi. Whenever there is a sutra, there will be different vibhaktis. For example, ikah यदि जगत शब्द चाल्यते अथवा बहुवृत्त शब्दः चाल्यते, तस्य षष्ठी विभक्ति भवति जगतः भूभृतः। तथैव इक् इति शब्दं चालयामश्चेत् इकः इति षष्ठी विभक्ति। यदा यदा सूत्रे षष्ठी विभक्ति उपयुज्यते तदा तदा तस्य स्थानि नाम तत्र आदेशादिकं भविष्यन्ति इति। अधुना इकः स्थाने केचन आदेशाः भवन्ति। कः आदेशः विहितः सूत्रे? इको यनचि इत्यत्र यण्। यण् इति पदमस्ति प्रथमान्तं। प्रथमा विभक्तौ यद्यत् उपयुज्यते तत् आदेशरूपेण विधीयते अथवा आगम इत्यादिकं रूपेण विधीयते। अधुना विधीयमानः कः अस्ति? यण् अस्ति। विधीयमानः यण्। यः विधीयमानः वर्तते सः प्रत्ययः। यः विधीयमानः नास्ति सः अप्रत्ययः। एवम् अवगतम्? एतेषु द्वयेषु एतयोः द्वयोः विधीयमानः कः? यन्। आदेशरूपेण सः विधीयते इति कृत्वा सः प्रत्ययः अस्ति।
अत्र प्रत्ययशब्देन विधीयमानः अयम् अर्थः भवति, तथा अवगन्तव्यम्। अविधीयमानः कः? इक्, इ, उ, ऋ, लृ इति अविधीयमानः खलु। अधुना इ, उ, ऋ, लृ एते अण् प्रत्याहारे आगच्छन्ति वा? अण् प्रत्याहारे आगच्छन्ति इति कृत्वा सूत्रे प्रथमं पदम् आसीत् अन्। यदा यदा अन् अविधीयमानः वर्तते तदा तत्र इ, उ, ऋ, लृ इति कथनेन सर्वेषाम् इकाराणां, सर्वेषाम् उकाराणां, सर्वेषां ऋकाराणां, सर्वेषां लृकाराणां ग्रहणं कर्तव्यम् इति अर्थः। एतस्य सूत्रस्य उपयोगः पुनः यदा वयं सन्धिप्रकरणम् आरप्स्यामहे तदा पुनः तं सूत्रार्थं दर्शयामि। एवम् अवगतं। यण् वस्तुतः यण् इति कथनेन य, व, र, ल, य, व, र, ल इति उच्यते। यण् इति कथनेन सः आदेशरूपेण विहितः अत्र अस्मिन् सूत्रे एको यणचि इत्यत्र। यः यः विधीयमानः वर्तते नाम यः यः अप्रत्ययः अण् वर्तते। पुनः एतत् सूत्रं दर्शयामि, तत् सूत्रं दर्शयित्वा अहं विवरणं करोमि। अण्, अण् वर्तते, अण् प्रत्याहारे इ, उ, ऋ अपि आयाति, य, व, र, ल इत्यस्यापि तत्र अन्तर्भावः भवति अण् इत्यत्र। किन्तु कीदृशः अण् स्यात् उच्यते अप्रत्ययः, यस्य विधानं न कृतं तादृशः इक् वर्तते। यस्य विधानम् अस्ति नाम यः अप्रत्ययः अस्ति य, व, र, ल सः आदेशरूपेण विहितः अस्ति इति कृत्वा सः अन् उदित अप्रत्ययः। यण् इति प्रत्ययः वर्तते, विहितः वर्तते, यस्य विधानं कृतं वर्तते इति कृत्वा सः प्रत्ययः। किन्तु अस्माकं कृते आवश्यकं किं चेत् अप्रत्ययः यस्य विधानं नास्ति। आदेशरूपेण आगमरूपेण यः विधीयमानः नास्ति सः अप्रत्ययः कः? इक् चेत् तत्र इक् इति कथनेन अष्टादशभेदाः स्वीकर्तव्याः इति अर्थः। इकारस्य अष्टादशभेदाः, उकारस्य अष्टादशभेदाः, ऋकारस्य अष्टादशभेदाः, लृकारस्य द्वादशभेदाः। केवल इ इति कथनेन तावदेव। किमर्थम् इन् इत्यत्र अष्टादशभेदाः न स्वीकर्तव्याः यण् इति कथनेन? क्षम्यताम्, यकार तु द्विधा एव, य प्लस अनुनासिक य, तस्य तु भेदद्वयमेव। चेत् तस्य भेदद्वयं स्वीक्रियते वा अनेन सूत्रेण? यदि तस्य सवर्णीयवर्णाः भवन्ति चेत् तत्र सवर्णीयानां ग्रहणं भवति वा इति चेत् न। कस्मात्? यतोहि सः विधीयमानः वर्तते। अस्माकं कृते तु विधीयमानः नावश्यकः, अप्रत्ययः इति कथनेन। एतावता स्पष्टम्। एतत् सूत्रं किञ्चित् क्लिष्टताम् आपद्यते। यदि स्पष्टमस्ति चेत् समीचीनम्, अन्यथा पुनः इको एनर्जि इत्यत्र अहम् एकं पदं दर्शयित्वा वदिष्यामि। अस्तु, तत्र सूत्रे पुनः अप्रत्ययः इति शब्दः नूतनतया तैः प्रयुक्तः। अप्रत्ययः इति शब्दः तदा एव ज्ञास्यते यदा प्रत्ययः इति ज्ञायते। चेत् प्रत्ययशब्दस्य अर्थः कः उच्यते? प्रतीयते नाम विधीयते इति प्रत्ययः। अत्र प्रत्ययशब्देन सफिक्स् इत्यादिकं न स्वीक्रियते। अत्र प्रत्यय इति शब्देन यः विधीयमानः वर्तते, यः विधीयते सः प्रत्ययः, यः प्रतीयते सः प्रत्ययः इति अर्थः। अस्तु, चेत्
प्रत्यय कह नः उच्यते अप्रतीयते अविधीयते, जिसका प्रिस्क्रिप्शन नहीं हुआ है उसको अप्रत्यय कहा जाएगा, है कि नहीं। तो अविधीयमान यह अन तथा उदित एवं अवगंतव्य। सूत्रार्थ वस्तुतः अत्र वर्तते। अविधीयमान यह अन, जिसका विधान सूत्र में नहीं किया गया, जिसका आदेश आगम आदि रूपेण जिसका विधान नहीं किया गया, वैसा वाला जो अन है, अन में से कोई भी वर्ण, वो क्या कहेगा, उसके सवर्णी से सारे सवर्णीय का ग्रहण किया जाएगा। और उदित जो है उसका भी कु इति कथनेन जितने भी उसके सवर्णीय क ख ग गंग उनका सारा ग्रहण किया जाएगा। चु इति कथनेन चु च छ ज झ य इन सब का ग्रहण किया जाएगा। इसी कारण हमने क्या किया, अकुह विसर्जनीयानाम कंठः अकु, कु इत्यत्र कु तु उक्तम, किंतु कु इति कथनेन के वर्णाः आगच्छन्ति चेत् अनेन सूत्रेण कु इति कथनेन क ख ग घ ङ एते सर्वे अपि स्वीक्रियन्ते। अनेन सूत्रेण, अस्य सूत्रस्य आधारेण उदित जितने भी हैं, उदित कहने से कु, यदि कु कहते हैं तो कु से सारे के सारे वर्ण क वर्ग के आ जाते हैं, वैसे सारे समझने। तद एवं अ इति अष्टादशानां संज्ञा, यदा यदा सूत्रे अ इति उच्यते, अ इति कथनेन यदि सः अविधीयमानः अवर्तते चेत् सर्वेपि अष्टादश भेदाः स्वीकर्तव्याः। यदि सूत्रे इ इति पदम् आयाति किन्तु यः अविधीयमानः वर्तते, अप्रत्ययः वर्तते चेत् अष्टादश भेदानां तत्र सवर्णसंज्ञा तेषां ग्रहणं कर्तव्यं। तथा इकार उकारो, तैः उदाहरणार्थम् उक्तम् इकारस्यापि तथैव उकारस्यापि तथैव अष्टादश भेदाः संग्रहणीयाः। तथैव ऋकारस्य तु 30, ऋकार इति कहने से 30 प्रकार का ऋ आ जाएगा। क्यों? क्योंकि उसके खुद के ऋकार के अष्टादश भेद है, प्लस लृ वर्ण भी वहाँ ऐड किया जाता है, क्योंकि वार्तिककार ने कहा है ऋ लृ वर्णयोः सावर्ण्यम इति। यहाँ उनकी पंक्ति आई थी, देखो, रु लृ वर्णयोः मितः सावर्ण्यम मध्यम। ऐसा कहने से रु के अष्टादश भेदाः, लृ वर्णस्य 12 भेदाः, सर्वे मिलित्वा 30, ऋकारस्य 30। तथैव यदा यदा सूत्रे लृ इति पदम् आयाति तदा किम् अवगन्तव्यं, लृकारः अपि 30 अवगन्तव्यं। तथैव एचः 12, ए इति कथनेन सूत्रे यदा एचो यवा यावः तत्र येच् इति उच्यते, यच् इति कथनेन, एचः इति कथनेन तत्र ए इति वर्णस्य 12 भेदाः स्वीकर्तव्याः। ए ओङ्, ए औच्, ए ऐ ओ औ इत्येषां सर्वेषां 12 भेदाः तत्र स्वीकर्तव्याः। अनुनासिक पृच्छते वा किमपि भवद्भिः? न? अस्तु। तथा अनुनासिक अनुनासिक भेदेन यवला द्विधा, यवल द्विप्रकारकं भवति। यकारः द्विप्रकारकः, व द्विप्रकारकः, ल द्विप्रकारकः। कथम् उच्यते तस्य अनुनासिक अनुनासिक इति भेदद्वयम्। अनुनासिक यकार अनुनासिक यकार तथैव वकार लकार अवगन्तव्यं। तेन अनुनासिकाः ते द्वयोः संज्ञा, तेषां संज्ञाद्वयं भवति। एका संज्ञा अनुनासिक संज्ञा, अपरा संज्ञा अनुनासिक संज्ञा इति। अस्तु, अधुना अग्रिमं सूत्रं प्रति गच्छामः। संहिता, संहिता संज्ञां प्रतिपादयति। संहिता इत्युक्ते किम्? परसन्निकर्षः संहिता इति सूत्रम्। परसन्निकर्षः संहिता, कः अस्य अर्थः? अर्थः तु सरलः अस्ति। एतेषां त्रयाणामपि सूत्राणां वर्णानाम् अतिशयितः सन्निधि संहिता संज्ञं स्यात्।
अतिशयितः सन्निधि, अतिशयितः समीपता संज्ञा इति सूत्रेण संहिता इति पदेन ज्ञायते। अवगतं? वर्णानाम् अतिशयसन्निधि यद् भवति सा संहिता इति पदेन ज्ञायते। अस्तु, संयोगः, संयोगः कः तद्विषये उच्यते। संयोगसंज्ञाविधायकमिदं सूत्रं हलोऽनन्तरा संयोगः। तस्य अर्थं पश्यामः। अच्, अच् इति कथनेन के के स्वीक्रियन्ते? सर्वेपि अच् इति कथनेन सर्वे स्वराः स्वीक्रियन्ते। अस्तु, अच्भिः इति तृतीया विभक्ति। अच्भिः अव्यवहिताः हलः संयोगसंज्ञा स्युः। यत्र यत्र स्वराणां व्यवधानं नास्ति, नाम राम इति पदं स्वीकुर्वन्तु अथवा इन्द्र इति पदं स्वीकुर्वन्तु। इन्द्र इत्यत्र इ वर्तते, ततः किं किं वर्तते? न, द, र, न, द, र। न, द, र इत्यत्र कस्यापि स्वरस्य व्यवधानं नास्ति। नाम किं? न, द, र इत्यत्र मध्ये कश्चन स्वरः नायाति, तदेव अर्थः। अज्भिः अव्यवहितः हलः संयोगसंज्ञाः स्युः। नाम किं? न, द, र इत्येषां परस्परं संयोगसंज्ञा भवति। संयोगः नाम किं? येषां मध्ये स्वरः न वर्तते। न प्लस द परस्पर संयोग, तेषां संयोगसंज्ञा। तथैव अन्यदपि अवगन्तव्यम्। अस्तु, चेत् संहिता तथा संयोगः एतत् स्पष्टम्। अधुना संहिता प्रथमेव सूत्रे अच् प्रकरणस्य इको यनचि इत्यत्र वृत्तिमध्ये संहिता इति पदम् आयाति। तदा अहं पुनः एतत् अत्र अस्मिन् सूत्रविषये पुनः पृच्छामि। स्मरणे भवतु, एतत् सूत्रं मेमरैस् कुर्वन्तु, तस्य उपयोगः श्वः भविष्यति। अस्तु, अन्ते सुप्तिङन्तं पदम्, पदसंज्ञाविधायकम् इदं सूत्रम्। पदसंज्ञा कस्य कस्य भवति? किं नाम पदम् इति पृच्छ्यते चेत् उच्यते सुप्तिङन्तं पदम् यस्य यस्य अन्ते सुबन्तप्रत्ययाः भवन्ति। सुबन्तप्रत्ययाः नाम के? सु औजस्, अम् औक्षस्, टाभ्याम्भिस्, गेभ्याम्भ्यस्, ngसिभ्याम्भ्यस्, गस् ओस् आम्, ङि ओस् सुप् एते सर्वेपि सुबन्तप्रत्ययाः। सिंपल सरल भाषया किं? राम इति शब्दं चालयामः खलु। रामशब्दस्य चालनार्थं ये ये प्रत्ययाः उपयुज्यन्ते राम इति शब्दे, ते सर्वेपि सुबन्त इति शब्देन कथ्यन्ते। ठीक है, रामः, रामौ, रामः ये रूप कैसे होता है? जब हम उसको सु औजस ये सारे प्रत्यय, सुबंत प्रत्यय जब ऐड करते हैं तब उनको सुब अंत ऐसे सारे प्रत्यय कहे जाते हैं। तो पद संज्ञा किसकी होती है? जिसके अंत में ये प्रत्यय लगाए गए हैं उनको बोलेंगे पदम। तो राम इतना शब्द पद नहीं है। जब हम रामः ऐसा कहते हैं तो उसकी पद संज्ञा होती है। केवल राम इतना प्रातिपदिक, उसकी पद संज्ञा नहीं है, क्योंकि हमने अभी तक सुबंत प्रत्यय उसको ऐड किए नहीं है। केवल गम धातु है, वो भी पद संज्ञा तस्य न भवति। यदा तत्र तिगंत प्रत्ययः तिप्तज्झस्, तिप्तज्झि, सिप्तस्थम, विवस्मस्थ, आतां ज, था, सातां ध्वम्, ईड्, वहि, महि एते प्रत्ययाः भवन्ति परस्मैपदिनः, आत्मनेपदिनः। ते प्रत्ययाः यदि गम धातोः सहितं ऐड क्रियन्ते तदा तत्र गच्छति इति पद इत्यस्य पद संज्ञा भवति। अस्तु, अनेन सूत्रेण किं? प्रकारद्वयं, सुबन्ताः केचन प्रत्ययाः, तिगन्ताः केचन प्रत्ययाः।
तिङ् इति केचन प्रत्ययाः। सुबन्ताः यस्य शब्देन सह उपयुज्यन्ते सः शब्दः पदसंज्ञया ज्ञायते, तस्य पदसंज्ञा भवति। तिङन्त तिप्तज्जि सिप्तस्थं विभुवस्मस् एते प्रत्ययाः वर्तन्ते, ते यदि शब्देन सह उपयुज्यन्ते सः शब्दः यदा गच्छति अयं शब्दः पदसंज्ञां प्राप्नोति, यतोहि तस्य अन्ते तिङन्तप्रत्ययाः विद्यमानाः सन्ति। सुबन्तं तिङन्तं च पदसंज्ञं स्यात् इति तस्य सूत्रस्य अर्थः। इति संज्ञाप्रकरणम्। अधुना भवतां सर्वेषां कृते समयः अस्ति। ये प्रश्नाः सन्ति संज्ञाप्रकरणविषये पृच्छन्तु। छिन्नसंशयाः विद्यन्ते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः। है कि नहीं? वेदांत पृच्छन्तु यद् यद् आवश्यकं तत् तत्, नो चेत् समापयामि। नहीं है प्रश्न? नहीं है ना, बहुत सारे। So I have a question, sir. This the Anudit Savarnasya cha pratyayah. So you already said it's a little bit confusing. So one basic thing that I understood, and I could be wrong, is that what they're saying is that there'll be something prescribed. And you use the example of Iko Yanachi. So in Iko Yanachi, for example, Yana is prescribed. Correct. And because they're saying Anudit Savarnasya, they are taking An, which is the second An, not the first one. So when it is the first An, we will always take the, we say, A, E, U. So they are all 18 forms of A, 18 forms of E, 18 forms of U. But when we are doing Apratyayah, which is Avidhanam, right? So that means is the second An, because we are doing Yan, that is where, because of Iko Yanachi, in Yan, Ya, Va, La, Ra, there is a Vidhan for that. No, they will प्रथमतया एतत् स्पष्टं भवेत्। सूत्रे कदापि कदापि इक् स्यात्, अच् स्यात्, यण् स्यात्। सः तु सर्वदा यण् प्रत्याहारे तु भवति एव। अच् अपि उदाहरणार्थम् इको यनचि एव स्वीकर्तव्यम्। इको यनचि इक् अण् प्रत्याहारे भवति एव। यण् इति अपि अण् प्रत्याहारे तु इन्क्लूड्स् भवति एव। अच् इति अपि अण् प्रत्याहारे इन्क्लूड् तु भवति एव। किन्तु यस्य विधानं कृतमस्ति तस्य सर्वेषां प्रकाराणां तत्र संग्रहः न कर्तव्यः, ग्रहणं न कर्तव्यम् इति सूत्रम्। ओके। यण् इत्यस्य विधानं कृतम् इति कृत्वा सर्वेषां सवर्णीयानां तत्र ग्रहणं न कर्तव्यम्। यकारस्य ये सवर्णीयाः सन्ति तेषां ग्रहणं न। किन्तु अधुना अस्मिन्नेव सूत्रे पदत्रयम्, इकः यण् अचि, विधीयमान केवल अण् वर्तते, यण् वर्तते, क्षम्यताम्, यण् वर्तते। अविधीयमानः कः? इक् अपि अस्ति, अच् अपि अस्ति। अधुना अच् कथनेन विभिन्नतया सूत्रं प्रतिपादयामि। प्रति प्लस् आ नाम आ इदम् उदाहरणम् अधुना प्रति प्लस् आ आगच्छति, प्रति आगच्छति। अधुना सन्धि तु भवति एव इको यनचि इति सूत्रेण, किन्तु आ इति तु अच् मध्ये न आयाति। अ इ उ ऋ लृ ए ऐ ओ औ चेत् आकारस्य ग्रहणं कथं कर्तव्यम् इति कृत्वा अविधीयमानः यः वर्तते तस्य कथनेन सर्वेषां वर्णानां स्वीकारः कर्तव्यः। नाम किम्? अत्र अयम् अच् इति कथितं खलु इको यनचि इत्यत्र विधीयमानः केवल यण् आसीत्, अच् तु अविधीयमानः आसीत्, अप्रत्ययः आसीत्। अप्रत्यय इति कथनेन यदा अकार तत्र आयाति अकारे सर्वेषाम् 18 भेदानां ग्रहणं, नाम आ इत्यस्यापि ग्रहणं कृतं।
तद् ग्रहणं कृत्वा प्रत्यागच्छति इति रूपं साध्यते इति तस्य अर्थः। Okay. So technically, this is one example we took, but technically there could be another sutra which would tell us something. This is vidhiyaman. So just for whatever is prescribed, we will not take the 18 forms. Outside of that, any other words or pratyaharas that are used, for them, we will use the 18 forms because they are avidhiyaman. That's the point, right? Correct, correct. Thank you. Thank you. इतोपि वैशाली जी? हाँ, सुबंत आणि तिडंत प्रत्यय जो है उसके बारे में थोड़ा सा बाद में आप बता दीजिए। मैं अभी बताता हूँ, हम लोगों को 2-3 थोड़ा मिनट हुआ है। नहीं। सुबंत माने कि अभी देखो शब्द के 3 प्रकार होते हैं, नाम, अव्यय और क्रियापद। हमने पढ़ा था पिछले, मतलब वहाँ जो हमने के में जो क्लासेस लिए, शब्द इन सारे के सारे शब्द इन तीनों में आ जाते हैं, इन तीनों कैटेगरीज में, नाम, अव्यय और क्रियापद। अभी नाम वो है जिसके अंत में सु औजस, इनको सु औजस ये जो है ना प्रत्यय, उनको सुबंत प्रत्यय कहा जाएगा, शुभ कहा जाएगा, शुभ। वो जिनके अंत में लगते हैं नाम, जिसके शब्द के अंत में सु औजस लगते हैं ना, उसकी पद संज्ञा इस सूत्र से हो जाएगी। उतना ही अर्थ है। एक हो गया। अव्यय को भी छोड़ दो, उनकी भी सुबंत संज्ञा से पद संज्ञा हो जाती है। अभी गम इत्यादि जो गम धातु, पठ धातु, उसके अंत में कुछ प्रत्यय लगते हैं, उनको कहा जाता है तिगंत प्रत्यय। तिप तस जी सिप थस थ मिब वस मस, इन प्रत्ययों को सुबंत प्रत्यय कहा जाएगा। वो सुबंत प्रत्यय यदि पठ धातु को लगते हैं ना, तो उस धातु की पद संज्ञा होती है। इतना क्लियर हुआ? तो सुप प्रत्यय जिसके अंत में लगते हैं उस नाम की पद संज्ञा हो जाती है। तिग प्रत्यय जिसके अंत में लगते हैं उस धातु की भी पद संज्ञा हो जाती है। तो शुभ जिसके अंत में है, तिंग प्रत्यय जिसके अंत में है, उन शब्दों की पद संज्ञा होती है। ऐसा ही सरल अर्थ है। अस्तु, एतस्य पुनः पुनः चिन्तनं कुर्वन्तु। अधुना अस्माभिः संज्ञा एव पठिताः, एतेषाम् उपयोगः अधुना आरप्स्यते। यदा यदा तत्र प्रकरणम् आयाति, प्रकरणं नाम टापिक् यदा यदा तत्र आयाति, तत्र तत्र एतेषां सूत्राणां वयम् उपयोगं तु कुर्मः एव। समापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम।